चिप्लुणकर महानसे हार्दम स्वागत। अम्मा एता किम? एतानि बृहती फलानि। एतैहि किम करोति? एतैहि प्रयस्तस्य निर्माणं करोमि। अस्तु अस्तु अहं पश्यन् भवामि। आदौ बृहती फलानि समीचीनतया प्रक्षाल्य कुट्टन्या कुट्टयित्वा जले स्थापयामः। एतेषु बृहती फलेषु उत्तमाः गुणाः सन्ति वा? कुतो न, सन्ति एव। बालं पथ्यं त्रिदोषघ्नं मध्यमं पित्तवर्धनं पक्वं श्लेष्मकरं विद्यात् समस्तं बृहती फलम्। इत्युक्ते? इत्युक्ते कोमलं बृहती फलं त्रिदोषहरं, मध्यमं बृहती फलं पित्तवर्धकं, अपि च पक्वं बृहती फलं कफकारकं भवतीति आयुर्वेदे प्रोक्तम्। इदानीं जले स्थापितानि बृहती फलानि एवं प्रकारेण निष्पीडयामः। एवं करणेन अस्य अन्तः विद्यमानानि बीजानि पृथक् भवन्ति। इदानीं चुल्यां भ्राष्ट्रं संस्थाप्य निष्पीडितानि बृहती फलानि स्थापयामः। जलमपि योजयामः। शरावं पिधाय दशनिमेषान् यावत् पचामः। दशनिमेषाः व्यतीताः। अधुनात्र लवणं, तिन्त्रिण्याः रसं, गुडं, किञ्चित् जलं च योजयित्वा मिश्रणं कृत्वा शरावं पिधाय पुनः 15 निमेषान् यावत् पचामः। तावत् उपस्करस्य निर्माणं कुर्मः। एतदर्थं भ्राष्ट्रे तैलं संस्थाप्य अत्र माषदलानि, मेथिकां, रक्तमरीचिकां च योजयित्वा किञ्चित् भर्जयामः। इदानीमत्र कृष्णनिम्बपर्णानि, तिलाञ्च योजयित्वा पुनः किञ्चित् भर्जयामः। माषदलानां वर्णस्य परिवर्तनं जातम्। तिलाश्च स्फुटन्तः सन्ति। भर्जनं पर्याप्तम्। अग्निं निर्वापयामः। उपस्करौयम् अनुष्णः भवतु। अनन्तरं पेषणं कुर्मः। इदानीम् उपस्करः अनुष्णः जातः। मिश्रकपात्रे आघर्षितं नारिकेलं, भर्जितं अनुष्णं च उपस्करं, जलं च योजयित्वा मसृणतया पेषणं कुर्मः। मसृणतया पेषणं कृतमस्ति। 15 निमेषाः व्यतीताः। बृहती फलानि सम्यक् पक्वानि। इदानीमत्र पेषितान् पदार्थान् योजयामः। जलमपि योजयामः। सम्यक् मिश्रणं कृत्वा क्वथनं कारयामः। जातं वा अम्बा? नास्ति भोः, 5 निमेषेषु सज्जं भवति। इदानीं क्वथनं जातं। पर्याप्तम्। अग्निं निर्वापयामः। अधुना प्रयस्ते व्याघरणं योजयामः। एतदर्थं
व्याघरणद्रव्यं तैलं सर्षपान रक्तमरीचिकायाः खण्डान् कृष्णनिम्बपर्णानि च योजयित्वा व्याघरणं कृत्वा प्रयस्ते स्थापयामः। इदानीं रुचिकरं प्रयस्तं ओदनेन सह भोक्तुं सज्जमस्ति। इदं प्रयस्तं भवन्तः अपि निर्मान्तु। धन्यवादाः। पुनर्मिलामः। राम राम।